सदन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखं तथैते येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् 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 संग्राम मृत्युमधिगम्य दिवं प्रयान्तु संग्राम मृत्युमधिगम्य दिवं प्रयान्तु संग्राम मृत्युमधिगम्य दिवं प्रयान्तु संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यद् प्रहिणोसि शस्त्रम् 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 लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी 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 खड्गप्रभानिकर विस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमं सुमदिन्दुखण्ड यन्नागता विलयमं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलम् रूपं तथैतदविचिन्त्य मतुल्यमन्यै वीर्यं च हन्त्रिहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनासनेन
त्रैलोक्यमेतदखिलं विपुनाशनेन रातं त्वया समरमूर्धनितेऽपि हत्वा त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्त नीतादिवं रिपुगणा भयमप्यपास अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते अस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी शूलेन पाहि